फलसमायुक्तां नानावस्तूपशोभितां रचनान्ते प्रयच्छामि गृहान् परमेश्वरि ईशा रचनां दक्षयज्ञविनाशिन्यै महाघोरायै योगिनी कोटिपरिवृतायै भद्रकाल्यै ह्रीं दुर्गायै नमः। पानार्थदकम् ओम जलं च शीतलं स्वच्छं नित्यं शुद्धं मनोहरं पानार्थन्ते प्रयच्छामि गृहान् हरवल्लभे इदं पानार्थदकमं दक्षयज्ञविनाशिन्यै महाघोरायै योगिनी कोटिपरिवृतायै भद्रकाल्यै ह्रीं दुर्गायै नमः। ओम दक्षयज्ञविनाशिन्यै महाघोरायै योगिनी कोटिपरिवृतायै भद्रकाल्यै ह्रीं दुर्गायै नमः। पुनराचमनीयम् अमुच्छिष्टमाप्य शुचिर्वा यस्या स्मरणमात्रतः शुद्धिमाप्नोति तस्यैते पुनराचमनीयकम् इदं पुनराचमनीयोदकमं दक्षयज्ञविनाशिन्यै महाघोरायै योगिनी कोटिपरिवृतायै भद्रकाल्यै ह्रीं दुर्गायै नमः। ताम्बूलम ताम्बूल আছে তো ताम्बूलটা কোথায় আছে वंगतस्मै ताम्बूलाय नमः वंगतस्मै ताम्बूलाय नमः। ओम फलपत्र समायुक्तं कर्पूरेण सुवासितं मया निवेदितं भक्त्या